भारतयात्रारतः नेपाल प्रधानमन्त्री पुष्पकमलदहल प्रचण्डः अद्य मध्यप्रदेश प्रवासे उज्जैनस्य विश्वप्रसिद्धे महाकालेश्वर मन्दिरे करिष्यति पूजनम्। इन्दौरनगरे विशेषार्थिकक्षेत्रस्य अपि कुर्यात् सः अद्य यात्राम्। दक्षिण अफ्रीका देशस्य केपटाउन नगरे ब्रिक्स समूहवर्ति देशानां विदेशमन्त्रिसमुपवेशनस्य द्वितीयं दिनम्। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य उपवेशने स्यात् सम्मिलितः। डॉक्टर एस जयशंकरः एतत् समुपवेशनात् पृथक् रूसदेशीय स्वसमकक्षं सर्गेई लाव्रोव इत्येतमपि सम्मिलेत्। मध्यप्रदेशस्य अमरकंटके जायमानस्य द्विदिवसीयस्य Y20 इत्येतस्य समूहस्य परामर्शोपवेशनपरम् अद्य द्वितीयं दिनं केन्द्रीयमन्त्री फग्गन सिंह कुलस्तेः भविष्यति। अत्र समापन समारोह कार्यक्रमे मुख्यातिथिः। आयोजने अत्र 29 वैदेशिकान् समेत्य शताधिकसंख्यायां स्युः प्रतिनिधयः उपस्थिताः। भारतीय अर्थव्यवस्थायै सुखदा वार्ता। मे मासे वस्तुसेवाकर संग्रह गतवर्षापेक्षया प्रतिशतं 12% वृद्धिम् अवाप्य 57,000,000 रूप्यकाणि यावान् जातः। क्रीडावार्तासु हॉकी क्रीडायां भारतीय कनिष्ठ पुरुष दलेन सृष्टः इतिहासः। चतुर्थवारं भारतीय दलेन कनिष्ठवर्गीयः एशिया चषकः विजितः। रोमाञ्चपूर्णे संघट्टे भारतेन पाकिस्तान दलम् एकगोलाङ्कापेक्षया 2 गोलाङ्कं समर्ज्य पराजितम्। खेलो इंडिया यूनिवर्सिटी गेम्स इत्यत्र शीर्षस्थानं प्राप्तुं संघर्षः तीव्रीभूतः। पंजाब विश्वविद्यालयः तावत् साम्प्रतम् अग्रत्वं भजते। अद्य भारोत्तोलन मल्ल स्पर्धा, बैडमिंटन, जूडो, योगादीनां स्पर्धाः आयोजिताः भवेयुः। अथ बैडमिंटन क्रीडायाः थाईलैंड ओपन इत्येतस्यां प्रतियोगितायां पुरुषैकलवर्गे भारतस्य किरण जॉर्ज इत्येतेन स्वसमग्रं प्रदर्शनं कृत्वा उपान्त्यचक्रे प्रवेशः प्राप्तः। पुरुषैकलवर्गे एव युवक्रीडकः लक्ष्यसेनः अपि उपान्त्यचक्रे प्रविष्टः। अद्य स्यात् उपान्त्यचक्रीया स्पर्धा। अभिवादे, अहमस्मि नारायण दत्त मिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। नेपालस्य प्रधानमन्त्री पुष्पकमलदहल प्रचण्डः भारतस्य आधिकारिकयात्रायां समागतः अस्ति। सः अद्य मध्यप्रदेशस्य उज्जैननगरम्, इन्दौरनगरं च गमिष्यति। तत्र उज्जैनस्य महाकालेश्वर मन्दिरे पूजाम् अनुष्ठास्यति। मध्यप्रदेशस्य राज्यपालः मंगूभाई सी पटेलः नेपाल प्रधानमन्त्रिणः तत्र आतिथ्यं समाचरिष्यति। इतः पूर्वं गतदिने पुष्पकमलदहल प्रचण्डः नवदिल्ली स्थिते हैदराबाद हाउस इति भवने प्रधानमन्त्रिणा मोदिना समं द्विपक्षीयां प्रतिनिधिमण्डलस्तरीयां च मन्त्रणां समाचरितवान्। अत्रान्तरे नेतृद्वयेन व्यापारोर्जासहितेषु क्षेत्रेषु आहत्य 7 सन्धिपत्राणि हस्ताक्षरितानि। भारतयात्रारतः नेपाल प्रधानमन्त्री पुष्पकमलदहल प्रचण्डः प्रधानमन्त्रिणं नरेन्द्र मोदिनं तदीय प्रशासनस्य नववर्षपूर्तिमालक्ष्य वर्धापितवान्। We are happy to see the remarkable transformation of India's economic and development landscape under the able leadership of Prime Minister Modi ji. I congratulate Prime Minister Modi ji on completion this week of 9 years in government with far-reaching achievement on many fronts. The relation between Nepal and India are age-old and multifaceted. These relations stand on the solid foundation built on the one hand by the rich tradition of civilizational, cultural, socio-economic linkage, and on the other by the two countries' firm commitment to the time-tested principle of sovereign equality, mutual respect, understanding, and cooperation.
नेपाल प्रधानमन्त्रिणा तावत् विद्युत् क्षेत्रे नेपालगताम् आवश्यकतां पूरयितुम् अपि भारतं प्रति कार्तज्ञं विनिवेदितम्। I appreciate India's import of 452 megawatt of power from Nepal and requested Prime Minister Modi ji for approval of the import of additional 1200 megawatt of power from Nepal, including 456 megawatt upper Tamakosi. I thank Prime Minister Modi ji for positive response. मध्यप्रदेशस्य अमरकंटके अनुवर्तमानस्य द्विदिनात्मकस्य Y1020 परामर्शोपवेशनस्य अद्य अन्तिमं दिनम् अस्ति। केन्द्रीयमन्त्री फग्गन सिंह कुलस्तेः समापन समारोहे मुख्यातिथिः भविष्यति। जलवायु परिवर्तनापदा समस्यायाः न्यूनीकरणे स्थायित्व जीवनशैली इति विषये एषा द्विदिनात्मिकी Y20 इत्येषा मन्त्रणा गतदिने आरब्धा आसीत्। केन्द्रीय पर्यावरण जलवायु परिवर्तन राज्यमन्त्री अश्विनी चौबेः उद्घाटनसत्रं सम्बोधितवान्। तेन कथितं यत् भारतं युवदेशत्वेन उदीयमानमस्ति चेत् युवभिः अपि भविष्यविषये चिन्तनीयम्। सः उक्तवान् यत् प्रकृतेः संरक्षणविषये विचारार्थम् अमरकण्टकात् सुष्ठुतमं स्थानं न भवितुमर्हति, यतोहि अत्र प्रकृति संस्कृति इत्युभयोः प्रदर्शनं दृष्टिगोचरं भवति। अत्र परामर्शोपवेशने 7 देशानां 19 प्रतिनिधयः सहभागितां समाचरन्ति, ये हि खलु विभिन्नेषु विषयेषु निजविचारान् प्रस्तुवन्ति। ध्येयं यत् अत्र उपवेशने देशस्य 400 प्रतिनिधयः अपि सहभागितां समाचरन्ति। दक्षिणाफ्रिकादेशस्य केपटाउन नगरे आयोजिते ब्रिक्स इत्येतस्य संघटनस्य विदेशमन्त्रिणाम् उपवेशने विदेशमन्त्री डॉक्टर एस जयशंकरः उक्तवान् यत् वर्तमानसमये वैश्विक परिवेशानुगुणम् अस्माभिः ब्रिक्स इति समूहसम्बद्धानां देशानां प्रमुखैः समसामयिकप्रकरणानि गभीरतया रचनात्मकतया अथ सामूहिकरूपेण चर्चितव्यानि। तेन इतोपि कथितं यत् नूतनाः समस्याः पुरातनरीत्या नैव समाधातुं शक्याः इति। The global environment today demands that we, the BRICS nations, approach key contemporary issues seriously, constructively, and collectively. Our gathering must send out a strong message that the world is multipolar, that it is rebalancing, and that old ways cannot address new situations. We are a symbol of change and must act accordingly. This responsibility is even greater as we contemplate the devastating after effects of the COVID pandemic, the stresses arising from conflict, and the economic distress of the global south. They underline the deep shortcomings of the current international architecture, which does not reflect today's politics, economics, demographics, or indeed aspirations. विदेशमन्त्री डॉक्टर एस जयशंकरः केपटाउन नगरे रूसदेशस्य विदेशमन्त्रिणा सर्गेई लावरोव इत्येतेन समं संवादं कृतवान्। अत्रान्तरे द्वयोः नेत्रोः मध्ये द्विपक्षस्तरीयाणि प्रकरणानि अथ ब्रिक्स G20 SCO इत्येभिः संघटनैः सम्बद्धानि प्रकरणानि अपि चर्चितानि। विदेशमन्त्री डॉक्टर एस जयशंकरः केपटाउन नगरे दक्षिणाफ्रिकादेशस्य विदेशमन्त्रिपदासीनया नालेदी पंडोर इत्येतया अथ सऊदी अरबदेशस्य विदेशमन्त्रिणा फैजल बिन फरहान इत्येतेन च सह मन्त्रणां समाचरितवान्। नालेदी पंडोर इत्यनया समं समाचरिते वार्तावधौ नेतृद्वयमपि भारत दक्षिणाफ्रिकादेशयोः राजनयस्तरीयसम्बन्धानां 30तमीं वर्षपूर्तिं सोत्साहम् आचरितुं सहमतिं प्रकटितवत्। एकस्मिन् ट्वीट सन्देशे डॉक्टर जयशंकरः उक्तवान् यत् द्वयोः देशयोः मध्ये रणनीतिकसहभागितापरा प्रगतिः समीक्षितं गता। प्रमुखान्ताराष्ट्रियमञ्चेषु सहयोगविषये अपि चर्चा समाचरिता। तत्रैव सऊदी अरबदेशस्य वित्तमन्त्रिणा सह समाचरिते संवादे रणनीतिकसहभागितापरिषदः माध्यमेन द्विपक्षस्तरीयसहयोगस्य समेधने अथ द्वयोः देशयोः सम्बन्धानां सुदृढीकरणविषये विचारः समाचरितः। भारतीयार्थव्यवस्थायै सुखदा वार्ता समागता। मे मासे वस्तुसेवाकर संग्रहः गतवर्षापेक्षया प्रतिशतं 12% वृद्धिम् अवाप्य 57,000,000,000 यावान् जातः।
जूनमासस्य प्रथमे दिने अपरत्र अर्थव्यवस्था क्षेत्रसम्बद्धा सुखदा वार्ता आगता। अर्थव्यवस्था सम्पृक्तानाम् आकलनानां कृते अनेकधा आङ्ग्लभाषया PMI इत्येतस्य शब्दस्य प्रयोगः जायते। PMI अर्थात् क्रयण प्रबन्धन सारणी इति। सेवा विनिर्माण क्षेत्रयोः स्थितिं परिमापयितुम् एतस्याः सरण्याः उपयोगः क्रियते। एतस्याः साहाय्येन हि विपणेः वास्तविकी स्थितिः परिज्ञातुं शक्या। तावत् मे मासिकी सेवा विनिर्माण क्षेत्रयोः PMI अर्थात् क्रयण प्रबन्धन सारणी 31 मासेषु सर्वोच्चस्तरे अस्ति राजमाना। तेलंगाना राज्यस्य स्थापना दिवसायोजनार्थं गोलकुंडा स्थिते दुर्गे एक भारतं श्रेष्ठं भारतम् इति भावनानुरूपम् अद्य प्रभृति द्विदिवसीयः उत्सवः आयोज्यते। केन्द्रीय संस्कृति पर्यटन पूर्वोत्तर क्षेत्र विकास मंत्री जी किशन रेड्डी स्वतन्त्रतायाः अमृत महोत्सवस्य भागत्वेन अद्य ध्वजारोहण पुरस्सरं समारोहस्य उद्घाटनं करिष्यति। अनन्तरम् अद्य सायं चित्रप्रदर्शनी, शास्त्रीय नृत्यादीनां विभिन्नानां सांस्कृतिक कार्यक्रमाणाम् आयोजनं भविष्यति। श्वः तावत् दिमसा, डप्पू, बोनालू, गुसादी सहितानां लोकनृत्यानां मनोमोहक प्रस्तुतिः आयोजयिष्यन्ते। एतदतिरिच्य राजा राममोहन रायाधारितायाः नाट्यप्रस्तुतेः अपि मञ्चनं करिष्यते। दिनावसानं च तावत् बहुभाषिकेण कवितापाठेन सह भविष्यति। तुर्कीय देशस्य निर्वाचनायोगः आधिकारिकरूपेण रज्जब तय्यब एर्दोआन इत्येतं राष्ट्रपतित्वेन उद्घोषितवान्। सः प्रतिशतं 52% अपि अधिकमतैः समं राष्ट्रपतिपदनिर्वाचने विजयम् अधिगतवान्। अवधेयास्पदम् एतत् यत् मे मासस्य 28 दिनाङ्के आयोजिते राष्ट्रपतिपदनिर्वाचने आहत्य 75,393,920,20 कोटि मतदातारः तुर्कीयदेशे मतदानं कृतवन्तः। एर्दोआन इत्येतस्य विरोधे तुर्कीयदेशस्य विपक्षिसमूहस्य 74-वर्षदेशीयः केमेल किलिचदारोग्लू इत्येषः राष्ट्रपतिपदाय स्पर्धायाम् आसीत्। तावत् एर्दोआन इत्येषः शनिवासरे संसदि शपथं ग्रहीष्यति, ततः च निजनूतनमन्त्रिमण्डलस्य घोषणाम् अपि करिष्यति। हॉकी क्रीडायां भारतीय कनिष्ठ पुरुष दलेन इतिहासः सृष्टः। चतुर्थवारं भारतीय दलेन कनिष्ठवर्गीयः एशिया चषकः विजितः। रोमाञ्चपूर्णे संघट्टे तावत् भारतेन पाकिस्तान दलम् 1 गोलाङ्कापेक्षया 2 गोलाङ्कं समर्ज्य पराजितम्। खेलो इंडिया यूनिवर्सिटी गेम्स इत्यत्र शीर्षस्थानं प्राप्तुं संघर्षः तीव्रीभूतः अस्ति। पंजाब विश्वविद्यालयेन गुरुनानकदेव विश्वविद्यालयम् अथ जैन विश्वविद्यालयं च पृष्ठीकृत्य पदकतालिकायां स्वकीयं शीर्षस्थानं सुरक्षितीकृतमस्ति। तावत् अद्य भारोत्तोलन मल्लस्पर्धा, बैडमिण्टन, जूडो, योगादीनां स्पर्धाः आयोजिताः भवेयुः। अथ बैडमिण्टन क्रीडायाः थाईलैंड ओपन इत्येतस्यां प्रतियोगितायां पुरुषैकलवर्गे भारतस्य किरण जॉर्ज इत्येतेन स्वसमग्रं प्रदर्शनं कृत्वा उपान्त्यचक्रे प्रवेशः प्राप्तः। अद्यतन्याम् उपान्त्यचक्रीयस्पर्धायां सः फ्रांसदेशस्य टोमा जूनियर पापोव इत्येतस्य साम्मुख्यं कुर्यात्। अवधातव्यम् एतत् यत् किरण जॉर्ज इत्येतेन चीनदेशीयः क्रीडकः वेंग होंग यांग इत्येषः 21-11, 21-9 इत्यङ्कान्तरालेन पराजित्य अन्तिमाष्टके प्रवेशः प्राप्तः। पुरुषैकलवर्गे एव युवक्रीडकः लक्ष्यसेनः अपि उपान्त्यचक्रे प्रविष्टः। लक्ष्यः अद्य मलेशियादेशीयं लियोंग जोन हावो इत्येतं सम्मुखी करिष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। संस्कृत में टेलीविजन की एकमात्र